ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। श्रीगुरुभ्यो नमः। वन्दे संस्कृतमातरम्। नमः सर्वेभ्यः महाशिवरात्रि पर्वणः शुभाशयाः। श्री शंकराचार्याः शिवानन्दलहरी इति स्तोत्रगुच्छे तत्र सर्वाणि पद्यानि अति सुन्दराणि एव। तत्र एकं वक्तुम् इच्छामि। शिवरात्रि पर्वदिने अस्माकं प्रार्थना का भवेत् इति ते तत्र वदन्ति। मा गच्छत्वमितस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन् आदिकिरात मामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगाः मदजुषाः मात्सर्यमोहादयः तान् हत्वा मृगया विनोदकणिका लाभं च सम्प्राप्स्यसि। अर्थः बहु सुलभः एव अस्ति। मा गच्छत्वम् इतस्ततो गिरीश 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 द्वावपि शुद्धौ एव। शङ्करं प्रार्थयन्ति शिवं, हे गिरीश इतस्ततः किमर्थं भवान् अन्यत्र गच्छति? मा गच्छ, डोंट गो। गिरीश, भो गिरीश. Between the bhakta, the devotee, and the god, so much of lenience. He sees him as his friend. Ma gachatvam itastato girishabho mayyeva vasam kuru. Mayi eva atraiva mama dehe eva vasam kuru. Anantaram swamin adi kirata. Bhavan kaha adi kirata. You are the first hunter. Adi kirata. Mamaka manah kantara simantare. Don't go elsewhere. Mama manaha eva. Mama manah kantara simantare. Kantara ityukte kim vanam. Mama manaha vanasadrisham asti. Tatra किं कुरु भवान्? वर्तन्ते बहुशो मृगाः. तत्र बहवः मृगाः सन्ति मम मनसि. के ते मृगाः? मात्सर्यमोहादयः. वर्तन्ते बहुशो मृगाः मदजुषाः. मदमत्ताः मृगाः सन्ति तत्र. मात्सर्य मोह इत्यादि अरिषड्वर्गाः. तान् हत्वा, तेषां हननं कृत्वा, तान् हत्वा मृगया विनोदकणिका लाभम्. मृगया भवान् किरातः. भवतः अतीव प्रिय कार्यं किं? मृगया हण्टिङ्ग्. मम मनः इति वने ये प्राणिनः सन्ति तेषां मृगयां करोतु. यु हण्ट् दोस् एनिमल्स् काल्ड् मदा मोह मत्सर विनोदकणिका लाभं च सम्प्राप्स्यसि. You will get the satisfaction, or at least you will be happy that you got something to hunt. Iti prarthayanti. Vayamapi etadrisha asmakam manasi yaha bhavana etadrishaah santi tan adi kirataha shivaha hatva asmakam manaha shuddham karotu iti prarthayamahi. Saha natarajaha anyah kavihi vadati अस्माकं जीवने जननम् अभवत्, शैशवं, कौमार्यं, यौवनं, वार्धक्यम्, एवं भिन्न भिन्न. I have done so many roles I have in my life. किन्तु भवादृश नटः, you are the master of art, acting. नटराजः, महानटः भवान् इति सः वदति. किमर्थम् एतद् उक्तवती इत्युक्ते स्तोत्रम् इत्युक्ते तत्रापि काव्यमस्ति. स्तोत्रकाव्यम् इत्येव तस्य नाम. The stotras are not just
there are some stotras where they full of adjectives, देवस्य विशेषणानि, किन्तु स्तोत्रे अपि काव्यमस्ति। अतः तादृश संस्कृतम् इत्युक्ते तत्र सर्वं रसः अस्ति एव, तद् आस्वादयन्तु इति उक्त्वा अद्यतन पाठस्य आरम्भं कुर्मः। तत्र कापि भगिनी हस्तम् उन्नीतवती, अन्ते अहं करोमि, अनलेस् इट् इस् नाट् वेरी इम्पार्टेण्ट्। बिफोर् ऐ स्टार्ट् द नाटक, तद्दिने एव उक्तवती, स्वप्नवासवदत्त कथायाः पूर्वभागः प्रतिज्ञा यौगन्धरायणम् इति, तदपि नाटकं, भासकृतम् एव नाटकम्। तत्र उदयन वासवदत्तयोः कथा अस्ति। अत्र इदानीं स्वप्नवासवदत्त, the great scholar M. Hiriyanna, he calls this as the vision of Vasavadatta. And V.S. Suktamkar, he has translated this book to English. He tells the dream of Vasavadatta. And Professor M. Hiriyanna calls this as the vision of Vasavadatta. प्रथमं किमर्थम् एतत् सर्वं करणीयं, किम् अभवत् पूर्वमिति किञ्चित् पूर्वतनीं कथां ज्ञात्वा अग्रे गच्छामः। अद्य कथमपि शिवरात्रि पर्व, किमपि कथाश्रवणं सर्वं भवति खलु। अद्य उदयनकथां श्रुत्वा अनन्तरं नाटकस्य साक्षात् आरम्भं कुर्मः। वत्सदेशः, तत्र राजा उदयनः, तस्य राजधानी कौशम्बी, द मॉडर्न डे अलाहाबाद, तत्रापि प्रयागस्य स्थलमेव, पुनः कोइन्सिडेन्स्। सः अत्यन्त दक्षः राजा, किन्तु सः धीरललितः नायकः। अस्माकं नाटके धीरललितनायकः, तस्य ललितकलासु अतीव आसक्तिः। एषा कथा कथासरित्सागरे अस्ति, मूलकथासरित्सागरे उदयनकथा अस्ति। प्रायः तेषु दिनेषु उदयनवासवदत्तयोः कथा, इदानीं रोमियो जूलियट कथा अतीव प्रसिद्धा, एवं बहु प्रेमिणां कथा भवति खलु, तथा उदयनकथा तेषु दिनेषु अत्यन्त प्रसिद्धा स्यात्। तत्र कथासरित्सागरे there are 125 tarangas. The story is divided into lambakas and sub chapters are tarangas. एकैकः कविः भिन्न भिन्न नाम ददाति, उल्लासः, कल्लोलः, एवं तत्र कथासरित्सागरे लम्बकः इति बिग चैप्टर तद् भवति, दीर्घ अध्यायः, तन्मध्ये तरङ्गाः भवन्ति। तत्र तृतीयलम्बके उदयनस्य कथा अस्ति। तृतीयलम्बकस्य प्रथम द्वितीय तरङ्गयोः उदयनकथा अस्ति। उदयनः वत्सदेशस्य राजा। सः यथा तस्य पिता किम् अभवत्, सः वृद्धः जातः, पुत्रे उदयने राज्यभारं समर्प्य सः वनं गच्छति। उदयनस्य यौगन्धरायणः, रुमण्वान्, वसन्तकः इति त्रयः मन्त्रिणः, सचिवाः। तत्र यौगन्धरायणः अत्यन्त स्वामिनिष्ठः, राज्यभक्तः अपि, रुमण्वान् अपि तथैव, सः अपि एकः मन्त्री। वसन्तकः किञ्चित् सः सखा इव, मित्रमिव उदयनस्य। एषः उदयनस्य पूर्वं वासुकिना दत्ता एका वीणा अस्ति, घोषवती इति तस्य नाम। He was gifted this veena, lute by Vasuki. The story Katha Sarisagara, it's a full treasure house of stories. For each it goes to some other story. अतः सर्वं अति दीर्घं भवति, तत् सर्वं न वदामि।
अस्तु, तस्य समीपे घोषवती इति वीणा अस्ति। उदयनः अत्यन्तनिपुणवैणिकः। सः किं करोति स्म? वीणावादनं कृत्वा, तस्य वीणावादनं श्रुत्वा मदगजाः अपि मन्त्रमुग्धाः भवन्ति स्म। एषः तेषाम् एवं दमनं करोति स्म. He used to tame the wild elephants. तदेव तस्य महान् आनन्दः भवति स्म. राज्यभारे तस्य आसक्तिः अधिका न आसीत्. सः किं करोति स्म? एतौ यौगन्धरायण रुमण्वान् मन्त्रिणौ अत्यन्तदक्षौ. अतः राज्यभारं तयोः हस्ते राज्यभारं समर्प्य एषः मृगया हण्टिङ्ग् मृगयार्थं गच्छति स्म. वीणावादनं करोति स्म. वीणावादनेन मदगजाः मन्त्रमुग्धाः भवन्ति स्म. एवमेव तस्य आसीत्. सः वासवदत्ता इति उज्जयिनी राज्ये चण्डमहासेनः इति राजा आसीत्. तस्य पुत्री वासवदत्ता इति आसीत्. तस्याः विषये एषः श्रुतवान्. सा अत्यन्तसुन्दरी अस्ति, अतीव चतुरा अपि अस्ति इति. कथं तां कन्यां पत्नीं करोमि इति एषः चिन्तयति स्म. तत्र किम् उज्जयिन्यां चण्डमहासेनः, तस्य नाम प्रद्योतः इति, सः अत्यन्त उग्रं तपः कृतवान् चण्डिकाम् उद्दिश्य. एक खड्गम्, एकं नडागिरि इति एकं गजं चण्डीदेवी तस्मै दत्तवती. तदारभ्य तस्य नाम चण्डसेनः, चण्डमहासेनः इति अभवत्. तस्य पालकः इति पुत्रौ वासवदत्ता इति एका पुत्री आसीत्. वत्सराजे उदयनः, उज्जयिन्यां वासवदत्ता. महासेनः प्रद्युतः अपि मम पुत्री तु अत्यन्त निपुणा, सुन्दरी, अत्यन्त लावण्यवती, रूपवती अस्ति. कः योग्यः वरः इति सः पुत्र्याः विवाहविषये चिन्तयति स्म. सः उदयनस्य विषये श्रुतवान्. एवम् उदयनः इति वत्सराज्ये अस्ति. सः अत्यन्त द्रष्टुमपि दर्शनीयः. सः शूरः, धीरः इति. सः किं करोति? मम पुत्रीं वीणां मम पुत्री भवतः समीपे वीणां शिक्षितुम् इच्छति. अतः अस्माकं राज्यम् आगच्छतु इति सन्देशं प्रेषयति दूतद्वारा. तदा योगन्धरायणः उदयनं वदति, मास्तु मास्तु, भवान् तत्र न गच्छतु. प्रद्योतस्य उद्देशः अन्यः अस्ति. स्ववशं कर्तुम् एवं करोति. अतः वासवदत्ता अत्रैव आगत्य वीणां शिक्षतु इति सन्देशं प्रेषयतु इति योगन्धरायणः सूचयति. उदयनः तथैव अस्तु इति पुनः प्रत्युत्तरं प्रेषयति. महासेनः चिन्तयति, अहं मम पुत्रीं तत्र प्रेषयामि चेत् जनाः किं चिन्तयन्ति? मास्तु मास्तु, एवं न करोमि, अहम् एकम् उपायं करोमि इति सः चिन्तयति. एषः उदयनः मृगयार्थं वनं गच्छति स्म. एकाकी तत्र वने घोषवती वीणया सह तत्र भवति स्म इति एषः जानाति. अतः सः एकम् उपायं करोति. एकं यन्त्रगज, सः गजः साक्षात् गजः न, यन्त्रगजः, गजसदृशः एव, तादृशं निर्माणं कृत्वा तत्र वने तं गजं प्रेषयति. गजस्य अन्तः सन्नद्धाः सैनिकाः. I think we have seen a similar movie somewhere. They open the drum. I think it was not elephant. अस्तु, अत्र एकः यन्त्रनिर्मितः गजः. तत्र अन्तः सैनिकाः, सशस्त्रसैनिकाः सन्ति.
तादृशं गजं नीत्वा भटाः नयन्ति विन्ध्याटव्यां यत्र उदयनः सञ्चारं करोति तत्र सः गजः तत्र प्रेषितः। अनन्तरम् एकः चारः आगत्य वदति उदयनं पश्यतु तत्र अत्यन्त विन्ध्यपर्वत इव अत्यन्त बृहत् गजः तत्र सञ्चरति। यदि तस्य वशं भवान् करोति तदा महासेनस्य नडागिरि इति अस्ति खलु, दट् नडागिरि विच महासेना has, it's a very strong elephant. You can own this elephant and both of you, and you can beat him. Pratimallaha, you can beat Pradyota and you can win over Vasantasena iti Charaha vadati. एवं वा इति एषः तत्र दूरात् पश्यति बृहत् गजः। सः किं करोति, अस्तु एवं करोमि इति सः वीणावादनम् आरम्भं करोति। सः गजः एवं सर्वं शिरः चालयन् मन्दं मन्दम् अग्रे गच्छति। गत्वा किञ्चित् दूरं गत्वा उदयनः किं करोति, भटान् सर्वान् भवन्तः गच्छन्तु, अहं घोषवत्या सह एकः चारः भवतु, अहम् एकाकी गच्छामि इति सूचयति। पुनः अग्रे गच्छति, किञ्चित् दूरं पुनः गच्छति, सः भटः अपि तथैव उदयनः वदति मास्तु भवान् अपि गच्छतु, अहम् एकाकी गच्छामि अग्रे इति। पुनः विन्ध्याट्याः अन्तः मध्यभागं नयति सः गजः उदयनम्। अनन्तरम् एषः वीणावादने मग्नः, तस्य अन्यत् किमपि एवं वञ्चनं कृतवान् इति किमपि न जानाति सः। वीणावादनं कृत्वा एवं तत्रैव तल्लीनः अस्ति। तदा यदा सः वनप्रदेशमध्ये गच्छति तदा गजस्य मध्यभागात् भटाः आगच्छन्ति, एतस्य बन्धनं कृत्वा, उदयनस्य बन्धनं कृत्वा महासेनस्य समीपं गच्छन्ति। महासेनः वदति एषः वध्यः न, he should not be killed or punished, but he should be imprisoned. सः कारागृहे भवतु, तत्र मम पुत्री एतस्य समीपं गत्वा वीणां शिक्षतु इति आदिशति। तत्र वासवदत्ता प्रतिदिनं उदयनस्य समीपं गत्वा वीणावादनस्य अभ्यासम् आरम्भं करोति। सा अपि सुन्दरी, एषः अपि सुन्दरः। तयोः उदयनः तु वासवदत्ता-विषये पूर्वमेव ज्ञातवान्। प्रायः वासवदत्ता अपि उदयनस्य विषये ज्ञातवती। अस्तु, एवं प्रतिदिनं तयोः मध्ये वीणावादन अभ्यासः भवति स्म। अत्र किम् अभवत्, वत्सराज्ये राजा नास्ति, उदयनः नास्ति। जनाः ज्ञातवन्तः यत् महासेनः अस्माकं राजानां कुटिलमार्गेण वञ्चनं कृत्वा बन्धीकृत्य कारागृहे स्थापितवान् अस्ति इति जनाः बहु क्रुद्धाः। तदा योगन्धरायणः वदति, न यद्यपि क्रुद्धाः वयम् असहायाः, यतः महासेनः, तस्य नाम एव चण्डमहासेनः, तस्य बलम्, आर्मी अतीव बलिष्ठम् अस्ति। अतः वयं तथा शक्त्या किमपि कर्तुं न शक्नुमः। किञ्चित् युक्त्या, बुद्धिबलेन किमपि उपायं कृत्वा पुनः वत्सराजम् अस्माकं देशम् आनाययामः, विल् ब्रिङ्ग् हिम् टु अवर् कण्ट्री इति योगन्धरायणः वदति। अनन्तरं सः किं करोति, योगन्धरायणः वेषपरिवर्तनं कृत्वा वसन्तकेन सह तद्राज्यं गच्छति। तत्र किमपि मन्त्रवादी, किमपि तथा वृद्धः, अहं किमपि विशेषविद्यां जानामि इति पुरप्रवेशार्थम् अनुमतिः आवश्यकी खलु, कथमपि उक्त्वा तत्र गच्छति। अनन्तरं उपायं कृत्वा तत्र सङ्गीतशालामपि आगच्छति। उदयनं सङ्केतेन, he makes sign languages, and उदयनः जानाति, ओहो एषः योगन्धरायणः, अनन्तरं सः विदूषकः एव इति। एतन्मध्ये
वसन्त वासवदत्ताम् अन्तः प्रेषयति on the pretext of Sharada Puja. The story is so big and very beautiful. As you keep reading Samskrita Bhashayam Katha Sarit Sagare etam katham patamah चेत् अतीव सरल पदानि एवमेव कथा अग्रे गच्छति बहु दीर्घा कथा अस्तु यदा वासवदत्ता अन्तः गत्वा शारदापूजां कृत्वा आगच्छति तावदभ्यन्तरे by then योगन्धरायणः किमपि रहस्यम् उदयनस्य कर्णे वदति अस्तु इदानीं योगन्धरायणः किम् उपायं कृतवान् अस्ति आगमनसमये मार्गमध्ये तत्र भटान् सर्वान् नियुज्य इदानीं वासवदत्तया सह उदयनः पलायनं कुर्यात् तथा उपायं कृतवान् अस्ति रात्रौ उदयनः वासवदत्तया सह रात्रि अटव्यां वने एव यापयित्वा अग्रिमदिने ते नगरं प्रविशन्ति अनन्तरम् अत्र उज्जयिन्यां सर्वे जानन्ति ओहो एषः उदयनः वासवदत्तया सह पलायनं कृतवान् इति महाराजः तदेव इच्छति स्म खलु मम पुत्रीम् उदयनः विवाहेन मम जामाता उदयनः भवतु इति तस्यापि इच्छा आसीत् सः पुत्रं गोपालकं प्रेषयति वत्सराज्यं प्रति अनन्तरं सन्देशं प्रेषयति राजा अपि सन्तुष्टः भवान् पुत्रः इव परस्पर किमपि वैरभावना मास्तु इति सन्देशं प्रेषयति अनन्तरम् अत्र वत्सराज्ये तयोः विवाहं गोपालकः एव कारयति द ब्रदर् वासवदत्ता's brother he takes all the responsibilities and their wedding in a large very grand scale and that happens अत्र किं भवति उज्जयिन्यां महासेनः उदयनस्य तथा वासवदत्तायाः चित्रपटम् आसीत् खलु तेषां somebody some artist had drawn beautiful pictures nowadays we talk about video weddings तदा अपि तथैव अभवत् तयोः चित्रपटयोः एव विवाह मङ्गलकार्याणि सम्पन्नानि तत्र गोपालकः अपि स्व राज्यं गच्छति उदयन वासवदत्तयोः विवाहः सम्पन्नः राजा अपि तदेव इच्छति स्म उदयनः अपि अत्यन्तप्रीतिपात्रा शिष्या एषा वासवदत्ता इदानीं राज्यम् आगतवान् अस्ति पूर्वमेव सः धीरललितनायकः अत्र नाटके सः इदानीं किं प्रष्टव्यं वासवदत्ता पत्नीरूपेण अस्ति अतः सः सर्वदा विषयासक्तः भोगासक्तः मृगया मद्य स्त्री किं वक्तव्यम् अनन्तरं तस्य अन्यदेकम् आसीत् योगन्धरायणः रुमण्वान् अत्यन्तसमर्थौ मन्त्रिणौ अतः अहं निश्चिन्तः भवामि कदाचित् भवति what type of king is this Udayana is there something to imitate from him तथा भासते किन्तु this minister was so he was such a loyal minister and even this type of ministers we see even in the Chanakya story such a loyal स्वामिनिष्ठः मन्त्री यदा भवति राज्यस्य एषः अतः निश्चिन्तः उदयनः सः पूर्ववत् पुनः कदाचित् वासवदत्तया सह समयं यापयति कदाचित् गोषवर्तीं स्वीकृत्य वनं गच्छति मृगयार्थम् एवमेव करोति स्म योगन्धरायणः चिन्तयति किम् एवम् एषः एवं करोति एषः पाण्डववंशजः उदयनस्य पूर्वतनकथा तथा भवति अत्यन्तप्रसिद्धवंशजः पूर्वजैः यत् पृथिवी प्राप्तम् एतत् एवं अन्येषां वशं करोति एवम् अलसः अथवा विषयासक्तः भूत्वा किं कुर्मः इति चिन्तयति सः रुमण्वता सह अन्यः मन्त्री अस्ति खलु तेन सह उपविश्य किं कुर्मः इति परस्परं चिन्तयतः अनन्तरं योगन्धरायणः सः जानाति स्म मगध देशः अस्ति पार्श्वे मगध इस् द प्रेजेंट डे बिहार
तत्रत्य राजा अतीव शूरः, सः एव अस्माकं परिपन्थी, ही इस् द काम्पिटिटर्। तस्य साहाय्यं वयं प्रार्थयित्वा कथमपि पुनः अस्माकं महाराजम् अस्य किञ्चित् राज्यम् इतोपि विस्तारं करणीयम् इति चिन्तयति। किन्तु सः एवमेव कारणं विना किमर्थम् एतस्य साहाय्यं करोति? मगधराजः सः दर्शकः इति आसीत्। तस्य अनुजा पद्मावती। Padmavati, in those days, this political this thing was so such that Yogandarayanaः चिन्तयति अस्माकम् उदयनः यदि पद्मावतीं परिणयं करोति, विवाहं करोति, तदा मगधराजः अस्माकं साहाय्यं करोति। किन्तु मगधराजः यावत् वासवदत्ता जीविता अस्ति तावत् पर्यन्तं स्व अनुजां पद्मावतीम् उदयनस्य पत्नी भवितुं सः न अङ्गीकरोति. Nobody will agree for this alliance, isn't it? As long as Vasavadatta is alive, nobody will give their daughter or sister to Udayana. Atra Udayanah kim? As long as Vasavadatta is alive, he will not marry somebody. He will not even agree or he is not ready to listen to this alliance at all. Tada Yogandarayanaः पुनः एकम् उपायं करोति. वासवदत्ता दग्धा, किमपि अग्नि दुरन्ते वासवदत्ता दग्धा इति वार्तां सर्वत्र घोषणां कारयति. तदा the story now, the present स्वप्नवासवदत्ता story is अनन्तरं किं भवति इति नाटके एव पश्यामः. अस्मिन् नाटकस्य आरम्भः कथं भवति इत्युक्ते योगन्धरायणः सः अपि सन्यासी वेषधारी अस्ति. एषा वासवदत्ता राजकुमारी राज्ञी, सा इदानीं सामान्य स्त्री आवन्तिका इति, अवन्तीदेशस्य कन्या इति, आवन्तिका इति तस्य स्वनाम वदति. तयोः प्रवेशः अत्र भवति. ततः नाटकस्य आरम्भः भवति. Because if I tell the complete story, even then the dialogues are very, very interesting. But still, let us stop here. Atra natakasya kanichana paribhashika padani, the technical words that are used in nataka. I would like to introduce you to these. This nataka itself in Natya Shastra, such an elaborate this description about everything pertaining to dramaturgy. अत्र किं नास्ति इति आश्चर्यं भवति. तत्र नाटकस्य आरम्भात् पूर्वं पूर्वरङ्गविधयः इति सन्ति. These are the preliminaries before the drama, commencement of the drama. There are in some texts they say in 19, Bharata tells 20, because there are so many other texts also. Tatra kim bhavati, and even now, even to this day, we see before the commencement of any program, be it a musical concert or a drama, pratamam dhvanivardhakasya pariksha bhavati. Each one, the gayakaha, वादकाः, ते सर्वे सर्वं सम्यक् अस्ति वा इति प्रथमं परीक्षणं कुर्वन्ति. नर्तक्यः, तेषाम् आगमनं निर्गमनं, द एंट्री एंड द एक्सिट, सर्वं बिहैंड द कर्टन अहं वदामि. केचन विधयः यवनिकायाः नेपथ्ये इत्युक्ते द ग्रीन रूम, तत्र रङ्गदेवता पूजा भवति, दिक्पालकानां बलिः तत्सर्वं भवति. बहु एवं विधयः भवन्ति. अनन्तरं नान्दी इति भवति. नान्दी इत्युक्ते नन्दयन्ति देवान् अथवा प्रेक्षकवर्गान् सर्वं, एव्रिबडि हर्षयति इति नान्दी इति
प्रार्थना, आशीर्वचन, शुभा, नमस्कारः एवं नान्द्यां भवति। प्रथमं नान्दी नान्दी पद्यं भवति। कदाचित् किं भवति, सूत्रधारः इति एकः अस्ति, सः आगच्छति, सः एव नान्दीपद्यं गायति। किन्तु भासस्य नाटके नान्द्यन्ते प्रविशति सूत्रधारः. दिस् इस् अ कामन् सेण्टेन्स् दट् इस् सीन् इन् आल् भासनाटकास्. तद्दिने उक्तवती, टी गणपतिशास्त्रिणा हस्तप्रतयः याः प्राप्ताः ते सर्वे भासरचिताः इति कथम् इति सर्वत्र समान अंशाः भवन्ति. नान्द्यन्ते ततः प्रविशति सूत्रधारः. It says the Sutradhara enters the stage after the Nandi. So Nandi has been done before the Sutradhara enters in Bhasanatakas. Otherwise, Nandi will be sometimes that the Ishtadevata Padyam Uktva Anantaram. The main job of Sutradhara is to introduce us to the Katha Vastu. He is like a bridge between the audience and the story of the Nataka. So Sutra means all the things that are in the Gayakas, the Vadakas, Natas. He is the stage manager. तत्र सञ्चालकः सः सूत्रधारः. सः आगच्छति, सः तेन सह एका नटी अपि आगच्छति. द्वावपि किमपि अद्यतन नाटकस्य विषयं किम् इति किञ्चित् सम्भाषणद्वारा उक्त्वा तेषां निर्गमनं भवति. Then the stage is left for the main artists. नान्दी इति तद् भवति. नान्दी इति पद्यं यत्र मङ्गलश्लोकः येन देवाः नन्दन्ति. अत्र प्रेक्षकवर्गः अपि नन्दति इत्यपि भवति. इतिवृत्तम् इत्युक्ते कथा, नाटकस्य कथा किं यदस्ति तद् इतिवृत्तम् इति नाम. And प्रस्तावना is the prelude. Prastavana, Sthapana, Nepatyam, these are all the different words given to that. And for each, there is a definition. It is not just somebody, I tell the Prastavana means this. Prastavana, अत्रापि सर्वत्र श्लोकरूपेण अस्ति. प्रस्तावना नाम किम् इति, स्थापना इत्यपि तस्य नामान्तरम्. Nepatyam is the curtain as well as the green room. They enter and exit the Nepatyam. Yatra पात्रधारिणः तेषां सिद्धता भवति. नायकः वा भवतु, अनन्तरं नर्तक्यः ततः आगच्छन्ति, तथा तत् सर्वं नेपथ्यम् इति. These are the technical words as we move to the drama. पुनः तत्र एकवारं वदामि. स्वगतम् इत्युक्ते तत्र यदा नायकः अथवा नायिका यः कोऽपि यत् पात्रं किञ्चित् एवं स्थापयित्वा, कदाचित् it's called Tripataka. With this posture, this mudra, if the Naika or somebody talks, it means that she is talking to herself. This Nataka is one such performance where every time the screen will not be drawn and no editing. यथा चलच्चित्रम् अस्ति तत्र पुनः पुनः कट् इति उक्त्वा तथा किमपि न भवति. नटाः, नट्यः, नायकनायिकाः, अन्यपात्राणि आगच्छन्ति, रङ्गमञ्चम् आगच्छन्ति. एकवारं यदा आगच्छन्ति अनन्तरम् अन्ते एव यवनिका एतत् भवति, नाटकस्य अन्ते. अतः मध्ये मध्ये किमपि तथा न भवति. अतः साङ्केतिकरूपेण यत्र स्वयं तत् किमपि अन्यैः न श्रूयते, अन्यैः इत्युक्ते अस्माभिः श्रूयते, किन्तु तत्र अन्यपात्राणि ये रङ्गमञ्चे भवन्ति तैः न श्रूयते.
So this Swagatam is a remark by the actors which is told to themselves. It is called aside, I think, stage remark. Many times when they have to talk to themselves. अत्र तु बहु तत्र स्वगतं यतः वासवदत्ता इदानीं वेषान्तरेण आगता अस्ति। तस्याः सा उदयनस्य अत्यन्त प्रियपत्नी। इदानीं योगन्धरायणः कथमपि तस्याः मनः परिवर्त्य उदयनस्य पुनः पुनः समर्थराज्यभारं यथा करोति तथा कर्तुं तस्याः साहाय्यं याचितवान् अस्ति. Somehow he convinces Vasavadatta to for this drama. We have heard such stories even in many great works, because when the hero is too much attached to the heroine, when he has forgotten all about his responsibilities, then somebody has to do the sacrifice. अत्र वासवदत्तायाः पात्रं किमर्थम् अत्यन्त प्रधानम् अथवा श्रेष्ठम् इत्युक्ते सा उदयनस्य प्रीतिपात्रा राज्ञी भूत्वा इदानीं सामान्य स्त्रीवत् तस्य कृते किमपि महत् त्यागं कर्तुं सा सिद्धा अस्ति. Naturally, she cannot behave like a queen. So whenever she feels very, very sad or whatever, be it happy or sad, sorrow, she has to talk to herself. Tada atra swagatam iti yatra swayam sa vadati अन्यैः न श्रूयते. प्रकाशः इत्युक्ते यदा स्वगतं वदति अनन्तरं किमपि उच्चैः वदति खलु, तत् प्रकाशः सर्वश्रव्यम्. नायकः उक्तवती, नायकः चतुर्विधाः भवन्ति. धीरोदात्तः यथा रामः नाटके, धीर उद्धतः दुर्योधनादयः, धीरललितः अस्माकम् उदयनः. तदा श्रीकृष्णस्य कथा यदा भवति सः अपि ललितकलासु आसक्तः. तादृशाः नायकाः धीरललिताः भवन्ति. अनन्तरं धीरशान्तः, यदा नाटके बुद्धस्य अथवा अन्यस्य कस्यापि किमपि अतीव मृदु शान्तस्वभावं चित्रयितुं यदा तादृशः नायकः भवति सः धीरशान्तः भवति. नायिका अपि अष्टविधनायिकाः भवन्ति. तत्र अति विस्तारभयेन तत् सर्वम् अत्र दत्तमस्ति. विदूषकः इति एकः अस्ति. सामान्यतया संस्कृतनाटकेषु विदूषकस्य पात्रं निश्चयेन भवति एव. सः विदूषकः लैक् अ जेस्टर्, तस्य नाम वसन्तका, कुसुम, एवं हिस् नेम्स् आल्सो विल् बि लैक् दट्. सः सर्वदा भोजनविषये अतीव आसक्तः. सः महाराजस्य प्रियमित्रं तथा अत्यन्त किं केवलं सः अत्यन्त विवेकी अपि. सामान्यतया ब्राह्मणवेषधारी भवति, भोजनप्रियः भवति. अनन्तरं महाराजस्य आप्त मित्रं. यदा महाराजः खिन्नः, when he is sad, एषः समाधानवाक्यं वदति. यदा सन्तुष्टः, he is just like a very close friend. विदूषकस्य पात्रं तथा. सः अत्यन्त चतुरः अपि. अनन्तरं प्रतिहारी इति द्वारपालिका भवति. कञ्चुकीयः इत्यपि अस्ति तस्य नाम, यतः he wears a long coat called कञ्चुकी, अतः कञ्चुकीयः इत्यपि अस्ति. अथवा काञ्चुकीयः, अत्र भासनाटकेषु काञ्चुकीयः, he is also an elderly person, वृद्धः, अन्तःपुरस्य प्रधानः. Usually he is the one who safeguards this queen's antahpura. सः अपि यदा कदापि तस्य हितवचनानि अपि वक्तुं सः समर्थः. काञ्चुकीयः, प्रतिहारी. अनन्तरम् अन्य द्वारपालः. प्रतिहारी इत्युक्ते या द्वारे तिष्ठति सा, अथवा महाराजस्य उभयपार्श्वे
व्यजनं सर्वं तस्य सेवां करोति। सामान्यतः प्रतिहारी इत्युक्ते द्वारपालिका एव। किमस्ति, कदाचित् कदाचित् आकाशभाषितम् इति एकम् अस्ति। आकाशभाषितम् इत्युक्ते he will just look at the sky. Oh, are you telling this? एवं. Thus, as I told, once the curtain is opened, there are no other, even the props and other things have to be just by the dimming or brightening of the lights, all these have to be done. So there are so many things that they have, like Akasha Bhashitam, some Asharirvani, some voice will be heard. He just looks up and tell, oh, are you telling this? Saha vadati patram tatanayakah va yah kopi tata vadati. So we will come to know that something is going to happen. Etat sarvam natake paribhashika padan. Paribhashika mainly, specially used in dramas. Yavanika. Yavanika is the curtain that you don't need. There is one more word called Vishkambaka. As we come to that part, I'll repeat once again. Vishkambaka ityukte between two scenes. Patra nati dvayam rangamancham agachatah. They are like, they narrate पूर्वतन वृत्तांतम अग्रिम भविष्यमान भूत भविष्य द्वयोः मध्ये किमपि सम्बन्धं कल्पयन्ति सम्भाषणद्वारा। तत् विष्कम्भक इति। तत्र शुद्ध विष्कम्भक, संकीर्ण इति। If the characters are secondary characters, it is called sankirna. If it is of a higher class, then it is called Shuddha Vishkambaka. Through those, introducing those characters on the stage, we'll come to know sometimes some yuddha has happened, somebody has lost, somebody has won. Everything cannot be shown on the stage. And the main role cannot come on the stage and tell, I won the war, like that, or whatever it is, something has happened. So through these characters, whatever has happened, or whatever is going to happen, this will be through their conversation. Vayam avagachamaha. Evam sarvam abhavat iti. Vishkambaka. It is called as Vishkambaka. So with that, I think we can proceed to the drama. If I have forgotten anything, we will discuss it later. Astu. Atra Purusha Patrani. The Bhasha. That day somebody was asking, almost in all Sanskrita Natakas, I cannot say all, in many of the Natakas, the use of Prakrita and Samskrita, both we see. And some say, no, only the Stri Patras and Nicha Patras, they speak Prakrita, it is not fair, tatha vadanti. किमपि तथा कारणं नास्ति इति अहं चिन्तयामि। यतः नाटकं सर्वजन मनोरञ्जकम्। All sorts of people, they come to watch these dramas. अतः सर्वे संस्कृतेन, तदा संस्कृतं व्यवहारभाषा आसीत्, तत्र संशयः नास्त्येव। किन्तु there were so many dialects. प्राकृतम् इति संस्कृतस्य एव, संस्कृतभाषया एव उत्पन्ना सा। एतत् किञ्चित् ग्राम्यम् अस्ति, तत् संस्कृतम्, इट्स् रिफैन्ड्। अतः even when we in the day-to-day life, the same person, when he speaks at home is different, when he goes to some function, the way he speaks is different. तथा भवति खलु? तथा नाटकेपि प्रधानपात्राणि, तत्रापि नायकः, मन्त्री, ये शिक्षिताः, पण्डिताः, तादृशाः सर्वे, पुरोहितः, ते सर्वे संस्कृतेन वदन्ति। स्त्रीपात्राणि, तत्र चेटी, अनन्तरं प्रतिहारी, विदूषकः संस्कृतमपि वदति, प्राकृतमपि वदति।
सः महाराजेन सह यदा वदति संस्कृतेन वदति, चेट्या सह यदा वदति प्राकृतेन वदति. इट्स् जस्ट a combination of Samskrita and Prakrita, so that everybody will enjoy the play. Prakritamapi Shuraseni, Magadhi, Ardhamagadi, Audri, many kinds are there depending on the regions. Tatra bhinnata asti. There are many variations of Prakrita. भासनाटके शौरसेनी प्राकृतम अधिकतया दृश्यते. And this merchant's language is different. This depending on their professions, this Prakrita also varies. भाषा अपि भिन्ना भवति. संस्कृतं प्राकृतं मिश्रितं भवति. अत्र नायकः, अस्माकं नाटकस्य नायकः उदयनः, सः वत्सदेशस्य राजा. योगन्धरायणः उदयनस्य प्रधानमन्त्री. रुमण्वान् उदयनस्य द्वितीयः मन्त्री. वसन्तकः उदयनस्य विदूषकः. उदयनस्य विदूषकः इत्युक्ते सः अपि मन्त्रीवत् एव अस्ति. उदयनस्य सखा. तस्य विदूषकत्वम् इत्युक्ते तस्य किञ्चित् मनोरञ्जनं, हास्य सम्भाषणानि तथा भवन्ति. ब्रह्मचारी अत्र एकः आगच्छति. लावाणकग्रामः इत्युक्ते इदानीं उदयनस्य एकः वैरी अस्ति आरुणि इति. सः राज्यस्य बहुभागं सः आक्रमणं कृत्वा सः आक्रमणेन जितवान् अस्ति. सो उदयनः इदानीं लावाणक इति ग्रामे तस्य वासः अस्ति. तत्रैव एषः योगन्धरायणः उपायं सर्वं करोति. तत्र अग्नि अपघाते तत्र लावाणकग्रामे वासवदत्ता दग्धा इति. योगन्धरायणः मन्त्री तस्याः साहाय्यं, तस्याः प्राणं रक्षितुं गतवान्. सः अपि अग्नौ दग्धः इति वार्ता सर्वत्र प्रसृता अस्ति. लावाणक इति ग्रामः. प्रायः लावाणकग्रामः मगधस्य पार्श्वग्रामः. Almost this is the border of Vatsadesha. So it's the last province of Vatsadesha towards Magadha. काञ्चुकीयः मगधे अन्तःपुरस्य अधिकारी ब्राह्मणः. काञ्चुकीयः अन्यः उज्जयिन्याम् अन्तःपुरस्य अधिकारी. अनन्तरम् आगच्छति ब्राह्मणः, भटौ, पद्मावती सेवकौ. स्त्रीपात्राणि. वासवदत्ता राज्ञः उदयनस्य प्रधानमहिषी. उज्जयिनी राज्ञः प्रद्योतस्य पुत्री. प्रद्योतस्य नाम चण्डमहासेना इति, तस्य पुत्री एषा. सा उज्जयिनी राजस्य पुत्री. आवन्तिका. इदानीं वासवदत्तायाः नाम किम् अस्ति इत्युक्ते आवन्तिका. अवन्ती इति उज्जयिन्याः अपरं नाम. आवन्तिका इत्युक्ते अवन्तीदेशस्य सर्वे ये उज्जयिन्यां वसन्ति तेषां सामान्यस्त्रीणाम् आवन्तिका इति वक्तुं शक्यते. छद्मवेषधारिणी. छद्म इत्युक्ते शी इस् इन् डिस्गैस्. सामान्यस्त्रीवत् आगता अस्ति योगन्धरायणेन सह. पद्मावती मगधराजस्य दर्शकस्य भगिनी. पिता नास्ति, माता इदानीं सा वानप्रस्थाश्रमे अस्ति. Padmavati Magadha Darshaka's younger sister is Padmavati. Agre Udayanasya Dvitiya Patni Bhavishyati. Angaravati iti. Angaravati Rangam na pravishati. Kevalam tasyaha nama tatra bhavati. Angaravati Pradyotasya Ragni Vasavadattayaha Mata. She is the queen of Ujjain. तापसी मगधराज्यस्य तपोवने विद्यमाना तपस्विनी. एक्चुअली राजमाता इति भवति. Padmavati's mother who is living now in the ashrama. Madhukarika Padminika Padmavatyah Sakhyau. Dhatri is Padmavatyah. Upamata is one who looks after Nani. Padmavati's the lady who looked after Padmavati.
since childhood. Vasundhara Vasavadattayaः धात्री. Vijaya Vatsarajasya Pratihari. Pratihari, I told somebody they will stand with a spear at the doorkeeper. Vijaya. अस्तु, अत्र नाटकस्य आरम्भं कुर्मः. किञ्चित् आरम्भं कृत्वा अनन्तरं प्रश्नोत्तराणि स्वीकरोमि. यतः तद्दिने उक्तवती केवलं प्रथम आरम्भिकश्लोकं कृत्वा अनन्तरं अग्रिमसप्ताहे पश्यामः. नान्द्यन्ते ततः प्रविशति सूत्रधारः. एतदुक्तवती. नान्दी समाप्ता, पूजा सर्वम्, अनन्तरं सूत्रधारः रङ्गं प्रविशति. एतत् केवलं भासनाटकेषु. सूत्रधारः वदति, उदय नवेन्दु सवर्णा वासवदत्ता बलौ बलस्य त्वां पद्मावतीर्णपूर्णौ वसन्तकम्रौ भुजौ पाताम्. पुनः मन्दं पठामि. उदय नवेन्दु सवर्णा वासवदत्ता बलौ बलस्य त्वां पद्मावतीर्णपूर्णौ वसन्तकम्रौ भुजौ पाताम्. अहं प्रथमम् अन्वयक्रमं वदामि, अनन्तरं पदस्य अर्थं वदामि. उदयनवेन्दुसवर्णौ, तत्र सन्धिः अस्ति. अत्र आसवदत्ताबलौ पद्मावतीर्णपूर्णौ वसन्तकम्रौ बलस्य भुजौ त्वां पाताम्. प्रथमं आङ्ग्लभाषया वदामि. प्रायः केवलम् एतत् पद्यम् अति विशिष्टम् इति नास्ति, तथापि अत्र चमत्कारः अस्ति. किम् अस्ति अत्र इत्युक्ते, अत्र मुद्रालङ्कारः इति वदामि. अत्र नाटकस्य प्रधानपात्राणि उदयनः, वासवदत्ता, पद्मावती, वसन्तका इति अस्ति. कविः चमत्कारेण अत्र बलरामस्य वर्णनं, बलरामस्य भुजयोः वर्णनं, मे द आर्म्स् आफ् Balarama, which are Udaya Navendu, the moon is rising moon. They are of the color, they very bright. Udaya Navendu Savarnau, Asavadatta Balau. Asava ityukte madhya, liquor. Asavadatta Balau, because of their languid, their like lazy. Balarama has always been portrayed as a lazy. He is no doubt a very valorous person. Still, he is always मद्यपानमत्तः इति वयं कथायां श्रुतवन्तौ. आसवदत्ता अबलौ इत्युक्ते अत्र अलसौ. पद्मावतीर्णपूर्णौ, they are very very handsome. पद्मा अवतीर्णपूर्णौ, they are very कोमलौ इति, very tender. वसन्तकम्रौ, कम्र इत्युक्ते मनोहरौ, वसन्तकम्रौ इत्युक्ते like the joy of the spring. तादृश बलस्य भुजौ, मे द आर्म्स् आफ् Balarama, त्वां पातां. प्रेक्षकवर्गम्, इदानीं नाटकस्य आरम्भः भविष्यति. अतः may this drama be without any obstacles, and may you enjoy this drama. With that, this is praising Balarama's bhuja, arms, which may protect you. May those arms of Balarama protect you. Udaya Navendu Sarnau. Udaya Nava Indu. Indoho Chandrasya yada Udayaha bhavati tasya samana kanti savarnam ityukte Udayamana Chandrasya kanti yutau आसवदत्ता बलौ मद्यपानेन ये शिथिलितौ अत्र अर्थः अलसौ इति. अलसौ पद्मा अवतीर्णपूर्णौ. अवतीर्ण इत्युक्ते अवतार. यथा पद्मं कोमलं भवति तथा कोमलौ. प्रतिपदस्य अतीव अत्र अस्मिन् पद्ये, if we dissect each and every word, then we find, oh, is this poem such beautiful?
तथा भाति, अतः तथा न कुर्मः। यतः अत्र उद्देशः किं? नाटकस्य प्रमुखपात्राणाम् अस्मिन् पद्ये योजनम्। अतः दट् आर् टेण्डर् वसन्तकम्रौ, यथा वसन्तमासे सर्वं सुन्दरं भवति, तादृशसुन्दरौ बलस्य भुजौ, बलरामस्य भुजौ त्वां पाताम् युष्माकं रक्षणं करोतु इति सः प्रार्थयति। अत्र स्थगयामः। अस्तु, इदानीं किञ्चित् प्रश्नोत्तरं पश्यामः। वीणा भगिनी। हरि ओं भगिनी। हरि ओम्। क्षम्यतां, स्लैड् न दृष्टं वा? स्लैड् तु दृष्टं भगिनी, अहं ह्यस्तनवर्गे उपस्थातुं न शक्तवती। यदि मया मम डैश्बोर्ड् मध्ये पश्यामि चेत् वीडियो नाट् अवैलेबल् प्रैवेट् इति वदति, किमपि द्रष्टुं न शक्यते। श्रूयते वा भगिनी? श्रूयते श्रूयते। न अहं चिन्तयन्ती अस्मि किम् अभवत् इति। किमपि न दृश्यते। यदि मम डैश्बोर्ड् पश्यामि चेत् तत्र वदति एषः वीडियो प्रैवेट् अस्ति इति। अस्तु, अत्र अन्यं पृच्छामि भगिनी, एकक्षणम्। अस्तु अस्तु। अरुण् कुमार् इति अस्ति महोदय। नमस्कारः महोदय। अन्य नाम अन्यत् अस्ति। मम नाम गीर्वाणी। अस्तु, वदतु। एतत् पुस्तकं कुत्र लभ्यते? अद्य ते एतन्मध्ये ते अप्लोड् कुर्वन्ति। यदा अद्यतन वीडियो अपि भवति, तन्मध्ये पुस्तकानां विषये अपि सूचना दीयते। धन्यवादः। लक्ष्मी। रिकार्डिंग फर्स्ट क्लास रिकार्डिंग न स्थापितं। Please have patience, madam. Maybe just wait for 1 or 2 days. Actually, I missed the first class. That's why I'm. No, I can understand your eagerness, but they will usually do immediately, in the sense the next day they will do. If it is not done, so they will definitely do. Okay, thank you. एकवारं स्मारयामि। सौम्या। सौम्या इति प्रतिपदार्थानि एवं अव्ययं लभते वा? कुत्र? भवती एतत् कोर्स् सैट् मध्ये लभते वा? PDF फैल्? न, पठ्यं लभ्यते भगिनी, यत् पठ्यं लभ्यते। अतः किं करणीयम्? अहं सर्वदा वदामि, एकं पुस्तकं स्थापयतु। If the PDF is sent, you can take a photocopy of that and you can number the shlokas. Like Anvaya Krama, you have an idea how to do that. So you can number the words and later you can understand the poem better. That can be done. अन्वयस्य पाठ्यं दीयते वा? न, सामान्य केवलं पठ्यं दीयते भगिनी। सर्वम् अन्वयक्रम सर्वम् अत्र श्रोतव्यम्, श्रुत्वा एतत् करणीयम्। धन्यवादः। पूर्णिमा भगिनी, वदतु। When I joined this class, you were the displayed was Natakasya Paribhashika Padani page was displayed, but you were talking about the starting of the story maybe. So yes, that actually the story is additional. I wanted to enlighten you about the story because when we start the Nataka, what has happened, who is Vasavadatta, Udayana, all that you should know, and her greatness. So तदर्थं स्लैड् तु एकमेव आसीत्, अहं जानामि। पारिभाषिकपदानां स्लैड् एव आसीत्, किन्तु कथा अनन्तरं तत्सर्वम् अहम् अधिकतया उक्तवती। स्लैड् केवलं तदासीत्। आमाम्, ओके। Other than that, I don't think there was any discrepancy in displaying the slides. Was there? No. Because I wanted to tell the story that has happened so far. Pratinga Yogandarayana katha sa atra nasti. अतः किमर्थं योगन्धरायणः अनन्तरं वासवदत्ता अत्र वेषधारिणौ आगच्छतः इति वक्तुं भवन्तः
अत्र आगतौ इति किमर्थम् इति मनसि प्रश्नः भवति खलु, अतः तं भागं कथारूपेण उक्तवती, तावदेव। स्लैड् मध्ये अस्तु तत्सर्वं नास्ति, अत्र कथाम् उक्तवती, तावदेव। अस्तु अस्तु गीता इति अस्ति, गीता अन्तिम, अनन्तरं समापयामः। गीता भगिनी। हरिः ओम् भगिनी। हरि ओम्। श्रूयते वा? श्रूयते वा? श्रूयते श्रूयते श्रूयते, सम्यक् श्रूयते। अस्तु भगिनी, तत्र कथामध्ये पद्यं वा श्लोकं वा किमपि अस्ति चेत् कण्ठस्थीयं करणीयं वा? कुत्र? कथामध्ये वा नाटकमध्ये वा? नाटकमध्ये वा? नाटकमध्ये। अहमस्मि खलु, अहं किमर्थम् अस्मि? न न न न न न न अहं न भवान् भवती अस्ति एव। भवत्याः प्रश्नः न अवगतः, किञ्चित् स्पष्टीकरोतु। In the natakam, if the padyam, are we supposed to learn them by heart? You are asking whether you should learn it by heart, is it? Yeah. Okay. I will ask you another question. What is your purpose of attending this webinar? Interest in the literature and the works of the noted personalities, which we otherwise can't sit and read. Excellent. Then, first is you enjoy the verses as well as the text. Then, Sure. if you can, यदि भवती कण्ठपाठं कर्तुम् इच्छति, निश्चयेन करोतु भगिनी. That's an added this thing. You will be more happier if you can by heart. But usually what happens when you are reading a drama, you cannot memorize. It is not like Subhashita, because the context, based on the context, the poems will be introduced. So it is not mandatory, and moreover, I cannot ask you to memorize the verses. Not the verses, Bhagini. Not the verses, Bhagini. Not the verses. Only if there are in between, there are some one or two verses of shlokas, padhyam or something like that. That's what I just had a doubt about it, so I just wanted to clarify. That's all that it is. No, the same thing I'm telling. There are see, Nataka means so many, whenever they have to tell so many ideas, it will be in the form of a verse. Okay. Verse will be explained, the Anvaya Krama, like me, how we arrange them in order, that everything I will explain word to word. But Kantasthikaranam bhavatyaha ichha, tatra nirbandhaha nasti. अस्तु वा, भवती इच्छति चेत् पुनः पुनः पठित्वा कण्ठपाठं करोतु, तत्र हानिः नास्ति। अस्तु, पूर्णिमा इति अन्य नाम अस्ति। नमो नमः महोदय। In the end, you today you took the first shloka. Yes. Actually, I am requesting you that would you please do Sandhi Vichcheda first, and then you will. अस्तु, करोमि। अग्रिम श्लोकतः प्रथमं पठामि, अनन्तरं सन्धिच्छेदं करोमि, अन्वयं वदामि, प्रतिपदस्य अर्थं वदामि, करोमि, चिन्ता नास्ति। धन्यवादः। यत्र सन्धयः सन्ति, किन्तु सन्धि नाम न वदामि, सन्धि समास इति केवलं तत्र उल्लेखं करोमि, because when we go into the details of sandhi samasa, then it cannot, it becomes only too Sandhi Vichcheda first, and then please go for Anvayas. This is my request. करोमि भगिनि। अस्तु, करोमि। अस्तु, समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्ति शान्ति शान्तिः। अग्रिम सोमवासरे 6:30 पुनः मिलामः।